वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। विहित प्रसिद्धत्वाद् विकल्पोत्र व्यवस्थया उदितानुदिते होमो दृष्टान्तौ अत्र सम्मतौ रजसश्च निवृत्तौ हि चतुर्थ्यां विदिरिष्यते। अनिवृत्तौ तु रजसः प्रसेदः परं मतः अत्र दक्षः अन्तर्गत रजासा चेत् चतुर्थे दिवसे निशि पुत्रार्थी संविषेत्तान्तु कन्यार्थी पंचमे हनि। चतुर्थे दिवसे रात्रौ रजो योन्यां हि दृश्यते मोहाद्य संविषेन्नारीम् अन्त्यजागमनं चरेत् इति वर्तते। एतस्मिन् विषये दक्षोऽपि एवम् आह। यद्यपि स्त्रीणां कृते चतुर्थे दिवसे यदि रजसः स्रावः यदि तदानीं नैव दृश्यते तर्हि शुद्धा भवति सा। चतुर्थे दिवसे रात्रौ पुत्रापेक्षीयः वर्तते सः स्त्रीसङ्गमनं करणीयम्। पुत्रापेक्षिणा स्त्रीसङ्गमः कर्तुं शक्यते। रजोदोष निवृत्त्यनन्तरमेव या स्त्री शुद्धा भवति तस्याः स्त्रियः समागमः इत्यत्रैव तात्पर्यं वर्तते। यदि स्त्रीसन्तानम् अपेक्षते तर्हि पञ्चमे दिने तादृशीं स्त्रियं गच्छेत्। चतुर्थे दिने स्त्रीणां यदि रजोदोषः भवति मोहात् यदि पुरुषः तां स्त्रीं यदि गच्छति तर्हि चण्डालस्त्रीगमनेन यः दोषः भवति तादृशदोषः तस्य भवति। अतः तत्तादृशं पापम् उपलभ्यते तस्य इति दक्षः एवं वदति इति उक्तम्। गोपिलोऽपि यद्ऋतुम् अत्युपरतशोणिता तदा सम्भवनकालः इति तदेव उक्तम् पुनः। यदा रजस्वला स्त्री मलिनरक्तारूप दोषवती भवति तदानीं तस्याः समागमः मास्तु। पुत्रस्य अथवा पुत्र्याः उत्पत्त्यर्थं तदैव कारणं भवति यदा सा शुद्धा भवति इति गोपिलस्य अभिप्रायः। मनुरपि एतदेव उक्तवान्। रजस्युपरते साध्वी स्नानेन स्त्री रजस्वला साध्वी गर्भाधानादि विहितकर्मयोग्या इति माधवीये व्याख्यातः। स्त्रीणां यदा रजोदोषनिवृत्तिः भवति तदानीं शुद्धस्नाना यदि भवति तदानीं सा साध्वी इति उच्यते। या साध्वी भवति तस्यां साध्व्यां पुनः गर्भाधानादि संस्कारस्य सा योग्या भवति। अतः अत्र साध्वीपदस्य एवं व्याख्यानं कृतम्। या गर्भाधानादि योग्या स्त्री सा साध्वीमता इति उक्तम्। स्मृतिभास्करे किमुक्तम्? ब्रह्मचार्येव पर्वण्याद्याश्चतस्रश्च वर्जयेत् इति याज्ञवल्क्यवचनविरोधात् न ऋतुभिः इतरैः सार्धम् इति मनुवचनविरोधात् एवं बहुस्मृतिविरोधात् चतुर्थेऽन्हि स्नातायाम् इति कात्यायनवचनम् चतुर्थेऽपि अधिगच्छेत् किमुत षड्रात्रिप्रभृतिषु संवेशनं श्रेयस्करम् इति दण्डापोपन्यायसूचनार्थम् इत्युक्तम् इति अत्र उच्यते। स्मृतिभास्करः इति कश्चन ग्रन्थो वर्तते। तत्रापि एतदेव उक्तम्। पर्वकालेषु रजोदर्शनम् आरभ्य चतुर्दिनपर्यन्तम् स्त्री अर्थात् रजोदर्शनं यदा स्त्रीणां भवति तदारभ्य
दिनचतुष्टयं यावत् स्त्रीं न गच्छेत्। अनिषिद्धसमये यदि स्त्री समागमं करोति तर्हि अनिषिद्धसमये यदि करोति तदानीं सः ब्रह्मचारी भवति। यद्यपि सः गृहस्थः, गृहस्थोऽपि स्वस्त्रीं योग्यकाले यदि गच्छति तर्हि सः ब्रह्मचारी एव भवति इत्यर्थः। अतः यः ऊढो न भवति, विवाहितो न भवति, स एव ब्रह्मचारी इति नार्थः। गृहस्थोऽपि ब्रह्मचारी इत्युक्तः। अत एव कृष्णस्तोत्रे श्रीकृष्णस्य स्तोत्रं वर्तते। तस्मिन् कृष्णस्तोत्रे कृष्णम् उद्दिश्य किमुच्यते? अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः इति वर्तते। सः कृष्णः अनादिब्रह्मचारी इत्येव उच्यते। कुतः एवमुच्यते? षोडशस्त्रीसहस्रेशः इति तत्रैव उक्तम्। षोडशोत्तर 8,100 पत्न्यः वर्तन्ते श्रीकृष्णस्य। अथापि सः स्वस्त्रीगमनादेव सः अनादिब्रह्मचारी भवति इत्युक्तम्। अतः विवाहितो यदि भवति तर्हि सः ब्रह्मचारी न इति न, सोऽपि ब्रह्मचारी भवति इत्युच्यते। अनन्तरम् याज्ञवल्क्यस्य अनिषिद्धसमये स्त्रीसमागमः विहितः सः ब्रह्मचारी भवति इति याज्ञवल्क्यस्य वचनविरोधः वर्तते इति ऋतुदिवसानन्तरम् ऋतुदिवसेषु अनिषिद्धदिवसान् विहाय अनिषिद्धदिवसान् स्वीकृत्य स्त्रीसमागमः नैव विधेयः इत्युच्यते। अर्थात् ऋतुदिवसेषु अनिषिद्धदिवसम् इति यद्वर्तते तद्दृष्ट्वा यदि स्त्रीं गच्छति तर्हि दोषाय न भवति इत्येतदेव उक्तम्। मनुवचनस्य विरोधोऽपि इति अनेकवचनानां विरोधेन एतदुच्यते। यद्यपि स्त्रीभिः पाकादिकं कर्तुं शक्यते वा न वा इति विचारः वर्तते। दिनत्रयानन्तरं चतुर्थे दिवसे यदि स्नाता भवति सा, तदानीं किं पाकार्थं सा शुद्धा वा अशुद्धा वा इति चेत् तदेव उच्यते। चतुर्थे दिने यदि स्त्री स्नानेन शुद्धा भवति, अतः तस्मिन्नेव दिने चतुर्थे अन्हि स्त्री पुनः पाकशालां गन्तुम् अर्हति, पाकमपि कर्तुं शक्यते। अत एव तां स्त्रीं तत्पतिः गच्छेत् इत्यपि वक्तुं शक्यते इति कात्यायनः सोऽपि वदति। अतः सर्वैरपि एतदेव उच्यते, चतुर्थे अन्हि स्त्रीणां शुद्धिः इति। यदि न भवति किं भवति? पतिर्वर्तते, पत्नी वर्तते। यदि पत्नी दिनत्रयं प्रति नैव पाकादिकं करोति, तदानीमेव यः पतिः वर्तते तस्य अत्यन्तं कष्टम् अनुभूयते। अध्ययनादिकं कर्तुं सौलभ्यं न भवति, कष्टाय भवति। पुनः चतुर्थे दिवसे स्नानेन शुद्धा सा भवति, तद्दिनेपि मास्तु सा अशुद्धा इति यदि घुष्यते तर्हि पुरुषस्य अत्यन्तं कष्टं भवति, तद्दिनमपि व्यर्थं भवति
यदि सः पाकक्रियायां व्यापृतो भवति ज्ञानक्रियायां कथं वा सः अधिगच्छति, ज्ञानक्रियायां कथं वा सः व्यापारं कर्तुं समर्थो भवति। अतः यदि स्नानेन सा चतुर्थे दिने शुद्धा भवति, अनन्तरं सा पुनः एतद् पाकादिकं कर्तुं सा अर्हति इत्युच्यते। तदपि उत्तरत्र पुनः एतद् नोक्तम्। अथापि दक्षिणदेशे एवं वर्तते, पाकादिकं कर्तुम् अनुमतिर्दीयते, परन्तु देवमन्दिरं नैव सा गच्छति। चतुर्थे अन्ये अपि सा देवमन्दिरं न गच्छति। पुनः पञ्चमदिने पुनः स्नानं कृत्वा सा देवमन्दिरं प्रवेष्टुम् अर्हा भवति इति अयं नियमः अत्र अस्माकं देशे वर्तते। अतः पाकादिकं कर्तुं शक्यते इत्येव उच्यते। एवञ्चेत् यदि चतुर्थे दिने एव यदि शुद्धा भवति, तर्हि षष्ठे दिने, सप्तमे दिने, अष्टमे दिने सा अशुद्धा वा इति विचार एव नास्ति इति अत्र उच्यते। दण्डापूपन्यायेन इत्युच्यते। अत्र दण्डापूपन्यायः इत्यस्य अर्थः कः? दण्डापूपन्याय इत्यस्य कैमुत्यन्यायः इत्येव अर्थः। किमुत? चतुर्थे अन्यः पुरुषः स्त्रीं गन्तुं समर्थः इति यद्युच्यते, तर्हि षष्ठे दिने, सप्तमे दिने स्त्रीं गन्तुं सः अर्हो भवति इति किं वक्तव्यम्? अतः दण्डापूपन्यायः कैमुत्यन्यायः इत्युच्यते। अर्थात् दण्डापूपन्यायः इत्यस्य अर्थः कः? दण्डापूपन्यायस्य अयमर्थः, कश्चन पुरुषः भिक्षां गत्वा सः अपूपान् स्वीकरोति। अपूपानां स्वरूपम् एवं भवति, अपूपानां मध्ये कश्चन रन्ध्रः भवति। एवञ्च तादृश बहु अपूपं भिक्षाटनं विदाय बहु अपूपं सः सम्पादयति। अनन्तरम् एकं दण्डं स्वीकृत्य तत्र तान् अपूपान् निक्षिपति। दण्डस्य मध्ये अपूपान् सः निक्षिपति। एवं तद् सः किं करोति? गृहस्थस्य, कस्यचित् गृहस्थस्य गृहे तन्निक्षिप्य स्नानपर्यन्तं स्नानं विदाय आन्निकं विदाय अहम् आगमिष्यामि, तावत्पर्यन्तम् एतेषाम् अपूपानां रक्षणस्य भारः तव कृते वर्तते इत्युक्त्वा स्नानादिकं प्रति सः गच्छति। गृहस्थः किं करोति तदानीम्? अपूपानाम् उपरि आशया सः अपूपान् भक्षयति। सर्वान्नपि अपूपान् भक्षयित्वा योऽयं दण्डः अवशिष्टः, तं दण्डमपि सः अग्नौ प्रक्षिपति। अनन्तरं भिक्षुकः पुनरायातः, स्नानादिकं सम्पूर्य सः भिक्षुकः पुनरायातः अपूपान् सः प्रार्थयति। तदानीं सः वदति, त्वया तत्र अपूपानां मध्ये कश्चन दण्डः आसीत् किल इति वदति। अत्र अस्माकं गृहे मूषिकाः बहवः सन्ति, स तु मूषिकः दण्डमेव भक्षितवान्। किं वदामि? अपूपानां भक्षणं पुनः मूषिकैरेव अपूपानामपि भक्षणं कृतम् इति किं वक्तव्यं वा? तदेव उच्यते दण्डापूपिकान्यायः इति। दण्डस्यैव भक्षणं तैः मूषिकैः कृतं चेत्
अपूपानां भक्षणं कृतम् इति किं वक्तव्यम्? अतः मत्समीपे किमपि नास्ति, सर्वमपि अपूपम् मूषिकैः भक्षितम् इत्युच्यते। एवञ्च अपूपानाम् अवशिष्टत्वम् न भवति इति वर्तते। एतदेव दण्डापूपन्यायः इति उच्यते, अथवा कैमुत्यन्यायः इति संस्कृतभाषायाम् एतदेव उच्यते। एवम् चतुर्थे अन्ये पुरुषाणाम् यद्यवकाशो भवति तर्हि षष्ठदिनस्य, सप्तमदिनस्य, अष्टमदिनस्य अवकाशो वर्तते इति किं वक्तव्यं वा इति उच्यते। परन्तु तदयुक्तम् एतत् न समीचीनम्। तत्रापि हारीत शङ्ख लिखित आपस्तम्भ कात्यायनादि वचनानाम् विद्यमानतया बहुस्मृतिविरोधस्य तुल्यत्वात् अतः विकल्प एव युक्तः। परन्तु हारीतः, शङ्खः, लिखितः, आपस्तम्भः, कात्यायनः इत्यादिभिरपि वचनानि लिखितानि वर्तन्ते। तत्र कात्यायनादीनां यानि वचनानि सन्ति तेषां स्मृतीनां विरोधः अस्मिन् विषये वर्तते। ते तु वदन्ति चतुर्थे अन्नि मास्तु पञ्चमे अन्नि स्त्रीं गच्छेत् इति ते वदन्ति। अत्र चतुर्थे अन्नि गन्तव्यं, गन्तुं शक्यते इति अत्र उच्यते। अत्रापि बहूनि वाक्यानि सन्ति, तत्रापि तस्मिन् विषयेपि बहूनि वाक्यानि सन्ति। एवञ्चेत् उभयत्र यदि बहुवाक्यानाम् उपलब्धिर्भवति तर्हि विकल्पः एव इत्यर्थः। चतुर्थे अन्नि वा भवतु, पञ्चमे अन्नि वा भवतु इत्यर्थः। कथं तत्र विकल्पस्य व्यवस्थितविकल्पः कथं कर्तुं शक्यते इति चेत् तदेव उच्यते। यदि स्त्रीणाम् रजोदोषस्य निवृत्तिः भवति तर्हि चतुर्थे अन्निः स्त्रीं गच्छेत्। यदि रजोदोषस्य निवृत्तिः चतुर्थे अन्निन् न दृश्यते तर्हि पञ्चमदिने स्त्रीणां समागमो भवेत् इति विकल्पः स्वीकरणीयः। वस्तुतस्तु चतुर्थे अन्नि पुत्रकामस्य गमनं न युक्तम्। चतुर्थे अहनिजातस्य अल्पायुष्यादि बहुदोषश्रवणः। पुत्रं यः यच्छति सः पुत्रापेक्षी पुरुषः चतुर्थे अन्नि यदि स्त्रीं गच्छति तर्हि अल्पायुष्यं तस्य पुत्रस्य भवति इति बहुदोषाणां श्रवणात् तद्दिनम् अयुक्तमेव। न च अकरणे प्रत्यवायदोषः नैव ऋतुस्नातां गच्छेत् इति वाक्यं वर्तते किल। एवञ्च ऋतुस्नाता सा, अतः यदि अगमने दोषः भवति वा इति चेत् अकरणे प्रत्यवायदोषः नास्ति। पञ्चमदिनप्रभृति ऋतुकालस्य सत्त्वा किमुक्तम्? यदा ऋतुकालः भवति तदानीं स्त्रीं गच्छेत्, एतावदेव वर्तते। यदा ऋतुकालः न भवति तेषु सर्वेष्वपि दिनेषु गन्तव्यं वा इति वा, अथवा यदा ऋतुकालस्य आरम्भः भवति तद्दिने एव स्त्रीं गच्छेत् इति वा नार्थः। ऋतुकाले स्त्रीगमनं करणीयं तावदेव वर्तते। पञ्चमदिने, षष्ठदिने, सप्तमदिने, अष्टमदिने ऋतुकालः वर्तते किल, अतः तदानीं स्त्रीं गन्तुं शक्यते इति उच्यते। न च ऋतौ गच्छेदेव इति नियमभङ्गः। ऋतुकाले गच्छेदेव इति नियमः नास्ति, नियमस्य अनिषिद्धविषयत्वात्। नियमः कुत्र वर्तते इति चेत् यतः सः नियमः योग्यता सत्त्वे पुत्राद्यपेक्षा विद्यमानत्वे सति अनिषिद्ध ऋतुदिनेषु स्त्रीसमागमो भवेत् इत्येव तद् अयं नियमः उच्यते। तावदेव नियमस्य एवमेव अर्थः अस्माभिः स्वीकरणीयः।
अन्यथा एकादशे अहनि त्रयोदशे अहनि स्त्रीणां समागमः मास्तु इति उक्तम्। तद्दिने स्त्री सङ्गः निषिद्धः। ऋतुकाले गन्तव्यम् इति वाक्यं स्वीकृत्य तद्दिने यदि पुरुषः न गच्छति तर्हि दोषाय भवति इति तत्रापि दोषस्य आपादनं भवेत्। रजोदर्शनानन्तरम् एकादशे अहनि तथा त्रयोदशे अहनि स्त्रीगमनस्य वर्जनीयत्वं प्रागेव अस्माभिरुक्तम्। अतः चतुर्थे अह्नि स्त्रीसङ्गमस्य अर्हता न भवति, सा त्याज्या भवति तद्दिने इत्येव समीचीनम् इति फलितोऽर्थः। संवेशने विशेषं तु याज्ञवल्क्यो ब्रवीन्मुनिः एवं गच्छन् स्त्रियम् क्षामाम् मखाम् मूलम् च वर्जयेत् स्वस्थ इन्दौ सकृत्पुत्रम् लक्षण्यम् जनयेत् पुमान्। स्वस्थ इन्द्रौ चन्द्रबले सति क्षामाम् कृशाम् मलवद्वासो व्रतविधानेन कृशामित्यर्थः। पुनः विशेषविचारान् याज्ञवल्क्यमुनिः स्त्रीसमागमविषये वदति। मुनुः वदति इति कुत्रचित् पाठः एवं वर्तते, याज्ञवल्क्यो वदति इति कुत्रचित् पाठः वर्तते। यदि दिनत्रयेषु अत्यन्तं या स्त्री रुग्णा भवति, वेदनायुक्ता भवति, तदानीम् आहारमपि यदि न स्वीकरोति सा अत्यन्तं कृशा भवति, तर्हि तां स्त्रीं पुरुषः मखानक्षत्रयोगे मूलानक्षत्रयोगे च तां स्त्रीं त्यजेत् इति उच्यते। चन्द्रबलयुक्तं यद्दिनं वर्तते तद्दिने यदि स्त्रीं गच्छति, एकवारं यदि स्त्रीं गच्छति तर्हि सः पिता उत्तमलक्षणयुक्तं पुत्रं प्राप्नोति इत्युच्यते। सकृत्पुत्रं लक्षण्यं लक्षणयुक्तं पुत्रं जनयेत् इत्यर्थः। तदेव तत्र मूले किमुक्तं, स्वस्थ इन्दौ सकृत्पुत्रं लक्षण्यं जनयेत् पुमान् इत्यस्य अयमेव अर्थः। सकृदेव गमनं करोति, लक्षणयुक्तं पुत्रं सः प्राप्नोति। कदा इति चेत् स्वस्थ इन्दौ इत्युक्तम्। अतः अर्थात् चन्द्रबलयुक्ते दिने यदि एकवारं स्त्रीं गच्छति तदानीमपि सत्पुत्रं सः प्राप्नोति इति उक्तम्। गच्छन् इति पूर्वार्धस्य पदम् उत्तरार्धे यदि संयुज्य यदि पठ्यते तर्हि एकदैव स्त्रीसमागमः भवेत् इति उच्यते। पुरुषः तदानीं लक्षणयुक्तं पुत्रं प्राप्नोति इति एतादृशमर्थं स्वीकर्तुम् अत्र शक्यते। श्लोके पुनः स्वस्थ इन्दौ इति वर्तते, अर्थात् चन्द्रबलं यदा विद्यते तदा इत्यर्थः। चन्द्रबलसत्त्वे स्त्रीसमागमः भवेत् इति तात्पर्यम्। चन्द्रबलम् इत्यस्य अर्थः कः इति चेत् स्वकीय जन्मराशिः इति भवति, तदारभ्य यत्र चन्द्रः भवति तावत्पर्यन्तं राशीणां गणनं करणीयम्। जन्मराशौ यदि चन्द्रः भवति तर्हि पुष्टिर्भवति, द्वितीयगृहे यदि भवति तर्हि सुखाभावः, तृतीये धनलाभः, चतुर्थे रोगप्राप्तिः, पञ्चमे कार्यनाशः, षष्ठे द्रव्यलाभः, सप्तमे राजसन्मानं भवति, अष्टमे मृत्युर्भवति, नवमे
भयम् उपजायते, दशमे कार्यसिद्धिर्भवति, एकादशे अर्थलाभः, द्वादशे बहुविध आपदः भवन्ति। एवं प्रकारेण चन्द्रबलं विचार्य क्षामाम् अत्यन्त चन्द्रबलं विचार्य स्त्रीं गच्छेत् इत्यर्थः। अत्र क्षामाम् इति वर्तते, तस्य अर्थः कः इति चेत् अत्यन्तकृशाम् इत्यर्थः। अनन्तरम् मलवद्वासो व्रतविधानेन कृशाम् इत्यर्थः। रजोदर्शनानन्तरम् मलसहितं यद्वस्त्रं वर्तते तादृशवस्त्रयुक्तस्त्रीं पुनः कृशा रजस्वला इयं कृशा इत्यपि उच्यते, तदेव क्षामाम् इत्युच्यते इति केचन वदन्ति। अतएव स्त्रीपुंसयोः आहारं तन्निमित्तं च आह बृहस्पतिः। तस्मादेव स्त्रीपुरुषाणाम् आहारनियमं च तस्य कारणं च बृहस्पतिः एवं स्मृतौ वदति। स्त्रीणां यदि शुक्रभागः अत्यधिकं भवति तर्हि स्त्री पुनः पुत्रीम् एव सा प्रसूते इत्युच्यते। पुरुषस्य वीर्यभागः यद्यधिकं भवति तर्हि पुत्रः जायते। तस्मात् पुरुषस्य वीर्याभिवृद्ध्यर्थं वीर्यवर्धकं स्नेहयुक्तम् आहारं भक्ष्यत्वेन स्वीकरणीयम्। तादृश आहारं सः पुरुषः भक्षयेत् इति उच्यते। स्त्रीणां कृते पुनः लघु आहारं दद्यात्। एवं यदि क्रियते तर्हि पुत्राणाम् उत्पत्तिर्भवति। वृष्यम् इति वर्तते, तस्य अर्थः कः इति चेत् वीर्यवृद्धिकरं यद्द्रव्यं वर्तते तस्य वृष्यम् इत्युच्यते। एतत् सर्वं वाहटः इति कश्चन आयुर्वेदग्रन्थः वर्तते। तस्मिन् वाहट इत्याख्ये आयुर्वेदग्रन्थे एतत् सर्वं लिखितं वर्तते। तद्दृष्ट्वा आयुर्वेदकोशं दृष्ट्वा एतत् सर्वं ज्ञातव्यम् इत्यपि उक्तम्। वृष्ट्या इत्यस्य वीर्यसेचनानुकूलः इत्यपि अर्थः वर्तते इति तत्रैव लिखितम्। मनुः किं वदति? मनुरपि पुमान् पुंसोऽधिके शुक्रे स्त्री भवत्यधिके स्त्रियः तमे पुमान् पुंस्त्रियो वा क्षीणेऽल्पे च विपर्ययः इति। मनुरपि एवं वदति। यदि पुरुषस्य वीर्यमधिकं भवति तर्हि विषमरात्रीष्वपि कदाचित् पुत्रस्य जननमेव भवति। यदि स्त्रीणां रजः यदि अत्यधिकं भवति तदानीं पुनः समरात्रिष्वपि कन्या एव जायते। अतः उभयोः यदि साम्यं भवति तर्हि नपुंसकः पुत्रः जायते इत्यपि उच्यते। अथवा पुत्रद्वयं यमिलौ अथवा यमिलौ इत्युच्यते। तत् यमिलानाम् उत्पत्तिर्भवति इत्युच्यते। स्त्रीपुरुषयोर्मध्ये उभयोः अपि यदि क्षीणता भवति तर्हि गर्भ एव न भवति इत्युच्यते। अतः वीर्यवर्धकं यदाहारं वर्तते, वीर्यवर्धकः आहारः वर्तते, तेन आहारेण पुरुषस्य वीर्यवृद्धिः भवति। आहारलाघवेन पुनः स्त्रीणाम् अल्पतापि भवति इति। समरात्रिष्वपि स्त्रीणां मध्ये यदि वीर्याधानं क्रियते तर्हि पुत्रोत्पत्तिरेव भवति इति
ज्ञातव्यम्। अर्थात् क्षीणे इति वर्तते, तस्य अर्थः कः इति चेत् निस्सारः इत्यर्थः। स्त्रीपुरुषाणां रजस्सु यदि वीर्ये सारः यदि न भवति तर्हि गर्भः नोत्पद्यते। समे इत्यस्य अर्थः कः इति चेत् स्त्रीपुरुषाणां वीर्यसामर्थ्यम् यदि समानं भवति तदानीं पुनः नपुंसकपुत्रस्य जननम् इति उवाच। अतः अपुमान् अर्थात् अपुमान् इत्यस्य अर्थः कः इति चेत् नपुंसकः पुत्रः जायते इत्यर्थः। पुमान् पुंसोऽधिके शुक्रे स्त्री भवत्यधिके स्त्रियः समे अपुमान् इत्यस्य नपुंसकः इत्यर्थः। पुंस्त्रियो वा क्षीणे अल्पे च विपर्ययः इति। समे साम्ये बीजद्वयस्य अपुमान् इत्यस्य नपुंसक इति यावत् इति मनुस्मृतौ तृतीये अध्याये 59 श्लोके 50तमे श्लोके एतदुक्तम्। पुंस्त्रियो वा यदि स्याताम् कारणम् तत्र किम् भवेत् तत्र बीजविभागम् तु यमस्त्वाह विधेततः। कदाचित् एवम् भवति, यमिलौ जायेते परन्तु तत्र एकः पुत्रः अन्या पुत्री एवम् भवति किल, तस्य कारणम् किम् इति चेत् तस्मिन् विषये यमः इति कश्चन स्मृतिकारः एवम् वदति। सम्भोगकाले यदि पुरुषः अत्यन्तम् अनुरागेण मोहितः सन् बहुवीर्यम् यदि सेचयति तर्हि तत्र यमिलमध्ये एकः पुत्रः एकः पुमान् अपरा स्त्री इति भवति। अथवा उभौ अपि पुत्रौ अथवा स्त्रीद्वयम् तत्र उत्पद्यते इति उच्यते। मनुस्मृतौ अपि श्लोके क्षीणे अल्पे च विपर्ययः इति वर्तते। तत्र विपर्ययः इति पदस्य गर्भाभावः इति अर्थः इत्युच्यते। स्त्रीपुरुषयोर्मध्ये निस्सारत्वम् यदि समानं भवति अथवा अल्पत्वम् यदि भवति तर्हि गर्भ एव न भवति इत्युच्यते। अयम् विषयः पूर्वस्मिन् श्लोकस्य तात्पर्यकथनप्रसङ्गे एव अस्माभिरुक्तम् इत्युच्यते। परन्तु ग्रन्थकाराः मनुस्मृति श्लोकानाम् तत्रस्थपदानाम् च अर्थम् उक्त्वा यमिलजनने कारणम् किम् इति प्रश्नम् विधाय तत्रैव एतदुत्तरम् उक्तमस्ति। अतः विपर्ययः इति पदस्य अर्थमपि तत्रैव उक्तम्। एतस्मिन्नेव प्रसङ्गे पुनः पदेन यत् तात्पर्यम् उपलभ्यते तत् पुनः अत्र उक्तम् इति ज्ञातव्यम् इत्युच्यते। हरये नमः। श्रीकृष्ण।